सुनिश्चितार्थाः संन्यासयोगाद्यतयः शुद्धसत्त्वाः हे ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे नक्रम् विपापम् परमेष्मभूतम् यत्पुण्डरीकम् पुरमध्यसक्तुस्थम् तत्रापि दक्रम् गगनम् विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्व महेश्वरः वेदोदधेः समुत्पन्ना अद्वैत अमृतपायिनम् वन्दे ब्रह्मानन्दतीर्थम् देशिकम् ब्रह्मरूपिणम् श्री ब्रह्मानंदयतीश्वर स्वामी भगवान की जय। सद्गुरुनाथ भगवान की जय।